ओम श्री इष्टदेवताभ्यो नमः स्वाहा। ओम श्री सर्वदेवताभ्यो नमः स्वाहा। ओम श्री क्षेत्रपालाय नमः स्वाहा। ओम श्री द्वारपालाय नमः स्वाहा। ओम श्री भास्कराय नमः स्वाहा। ओम श्री नक्षत्राय नमः स्वाहा। ओम श्री गणाधिपतये नमः स्वाहा। ओम श्री गणनारायण नमः स्वाहा। ओम ओम भूर्भुवस्सतः भर्गो देवस्य धीमहि प्रचोदयात् स्वाहा। ओम श्री सप्तसचाय नमः स्वाहा। ओम श्री चित्सचाय नमः स्वाहा। ओम श्री कृतिसचाय नमः स्वाहा। ओम श्री प्रजापतये नमः स्वाहा। ओम श्री दुर्गे पद्मजानाय नमः स्वाहा। ओम भूर स्वाहा स्वाहा। ओम श्री शुक्राधिपतये नमः स्वाहा। ओम श्री इष्टदेवताभ्यो नमः स्वाहा। ओम श्री रोहिणी नमः स्वाहा। ओम श्री सर्पाय नमः स्वाहा। ओम श्री द्वारपालाय नमः स्वाहा। ओम श्री भास्कराय नमः स्वाहा। ओम श्री इष्टदेवताभ्यो नमः स्वाहा। ओम श्री कुलदेवताभ्यो नमः स्वाहा। ओम श्री दुर्गानाय नमः स्वाहा। ओम श्री महेश्वराय नमः स्वाहा। ओम श्री चित्तचाय नमः स्वाहा। दुर्गा भ्याय विष्णु विष्णु तसाद्यो वर्तमान मासे आद्यो वर्तमान मासे उत्तमे मासे अमकराशिस्ते भास्करे अमकराशिस्ते भास्करे वृषराशिस्ते भास्करे अमक पक्षे शुक्ला पक्षे अमकतितो तस्मै अमक गोत्रस्य पाद्वै गोत्रस्य अमक नाम कीर्तना बलमस्य देवस्य मम माम यजमानस्य शास्त्रिकस्य सापुत्रस्य परिवारस्य युक्तस्य सोस्पाक्षे पूर्वदीर्घायु मनने तद्या श्रुति समिति अष्टम दशा प्राणुक्ता फल फल त्रिपुर काम काम बाजी मासी दादेव कल्पना से सिस्टंडी हम गलमा खांदा अपने कसमा।